कठिनमस्ति लुप्तं मे हृदयं हि बहु कठिनमस्ति लुप्तं मे हृदयं हि कोऽपि तदन्विष्य हि आनयतु बहु कठिनमस्ति लुप्तं मे हृदयं हि कोऽपि तदन्विष्य हि आनयतु कुत्र गत्वा अभियोगं लिखामि कोऽपि कृपया वदतु रोदिमि वा हसामि वा करोमि किमहम् रोदिमि वा हसामि वा करोमि किमहम् बहु कठिनमस्ति लुप्तं मे हृदयं हि कोऽपि तदन्विष्य हि आनयतु कुत्र गत्वा अभियोगं लिखामि कोऽपि कृपया वदतु रोदिमि वा हसामि वा करोमि किमहम् रोदिमि वा हसामि वा करोमि किमहम् तत्त्वसीमायाः अग्रे न गच्छामि स्यात् नयने तदीयमुखं हि कथमहं तां दर्शयामि उन्मत्तत्त्वसीमायाः अग्रे न गच्छामि स्यात् नयने तदीयमुखं हि कथमहं तां दर्शयामि सा हि रमणीयतमा तादृशी कापि नास्ति रे भगवन् तदीयं रूपं हानिकारमेव न जानामि कीदृशम् उन्मतत्वं प्रवृद्धम् रोदिमि वा हसामि वा करोमि किमहम् स्वप्नेषु आगच्छन्ति तस्याः आलिङ्गनं भवति कदा कति कालपर्यन्तं माम् एवं सन्तापयति सा स्वप्नेषु आगच्छन्ति तस्याः आलिङ्गनं भवति कदा कति कालपर्यन्तं माम् एवं सन्तापयति सा कुत्रापि पश्यामि चेत् प्राप्तं तदेव दृश्यं मार्गो मम प्रयाणं मम सा हि मम लक्ष्यम् उन्मत्तपरिसरेण हि जागृता मदाशाः रोदिमि वा हसामि वा करोमि किमहम् बहु कठिनमस्ति लुप्तं मे हृदयं हि कोऽपि तदन्विष्य हि आनयतु बहु कठिनमस्ति लुप्तं मे हृदयं हि कोऽपि तदन्विष्य हि आनयतु कुत्र गत्वा अभियोगं लिखामि कोऽपि कृपया वदतु रोदिमि वा हसामि वा करोमि किमहम् रोदिमि वा हसामि वा
करोमि किमहम्।